ॐ श्रीर्णहरता गणेश स्तोत्रम्। अथ ध्यानम्। ॐ सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्ध्यैर्युतं तं प्रणामि देवं, सिद्ध्यैर्युतं तं प्रणामि देवम्। ॐ सृष्टयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्यावधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्यावधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छवे सिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणाहर स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत, कुबेर समतां व्रजेत। ॐ सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्यावधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्यावधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणहर स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरा समतां व्रजेत, कुबेरा समतां व्रजेत। ॐ सृष्टयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत, कुबेर समतां व्रजेत। ॐ सृष्टयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः। सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्यावधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्यावधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छवे सिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणाहर स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत, कुबेर समतां व्रजेत। ॐ सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्यावधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्यावधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणहर स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरा समतां व्रजेत, कुबेरा समतां व्रजेत। ॐ सृष्टयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत, कुबेर समतां व्रजेत। ॐ सृष्टयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्यावधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्यावधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छवे सिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः। सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः। सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणहर स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत, कुबेर समतां व्रजेत। ॐ सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्यावधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्यावधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छविसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणहर स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरा समतां व्रजेत, कुबेरा समतां व्रजेत। ॐ सृष्टयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणहर स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत, कुबेर समतां व्रजेत। ॐ सृष्टयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्यावधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्यावधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छवे सिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणहर स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत, कुबेर समतां व्रजेत। ॐ सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्यावधे देव्या गणनाथ प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्यावधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणहरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरासमतां व्रजेत, कुबेरासमतां व्रजेत। ॐ सृष्टयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत, कुबेर समतां व्रजेत। ॐ सृष्टयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्यावधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्यावधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्छवे सिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। शशिना कान्तिविद्यर्थं पूजितो गणनायकः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। इदं तृणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत, कुबेर समतां व्रजेत। ॐ सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। महिषस्यावधे देव्या गणनाथः प्रपूजितः सदैव पार्वती पुत्रः ऋणनाशं करोतु मे। तारकस्यावधात् पूर्वं कुमारेण प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तृणहरस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरासमतां व्रजेत, कुबेरासमतां व्रजेत। ॐ सृष्टयादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्यावधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपवादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं तृणहरिस्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत, कुबेर समतां व्रजेत। ॐ इति श्रीऋणहर्ता गणेश स्तोत्रम्। ॐ गङ्गणपतये नमः।